ऋणग्रस्तरणान्तु ऋणमुक्तिः कथं भवेत्। ब्रह्मवाचः वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। श्रीमदाङ्गारकस्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् अंगारको देवता मम ऋणविमोचनार्थे जपे विनियोगः। ध्यानम् रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकामफलप्रदः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः। धरात्मजकुजो भौमो भूमिजो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः। एतानि कुजनामानि नित्यं यः प्रयतः पठेत्। ऋणाञ्च जायते तस्य धनं प्राप्नोत्य संशयम्। अंगारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते मामशेष ऋणमाशु विनाशय।